श्री गुरुभ्यो नमः। हरि ओम। निर्मथ्योग्रभवार्णवे निजमनोभीष्टं दिशामीति यः सम्यग्ज्ञापयितुं करेण विलसन्मन्थानमन्येन च रम्यं दामदधन्महेशरजतग्रामश्रियोऽलङ्कृतिः कर्मन्धीश्वरभक्तिबन्धनवशप्रीतोऽस्तु कृष्णप्रभुः। हयग्रीव हयग्रीव हयग्रीवेति यो वदे तस्य निःसरते वाणी सुकन्या प्रवाहवत्। श्री गुरुभ्यो नमः। अन्ते कृष्णस्मरणदं भवतापत्रयापहम् इत्याद्युक्तदिशा यदि वयम् अन्तकाले श्रीकृष्णं स्मरामः तर्हि आदिभौतिक आध्यात्मिक आदिदैविकरूप तापत्रयस्य ध्वंसः भवति, नाशः भवति इति। तथा च अन्तकाले श्रीकृष्णस्मरणं भवेत् चेत् अस्माभिः किं कर्तव्यम् इत्युक्ते, प्रत्यहं प्रतिक्षणमपि यदि श्रीकृष्णं प्रतिनित्यं स्मरामः तर्हि अन्तकालेपि तस्य स्मरणं सम्पद्यते। अतः यथामति श्रीकृष्ण कथाश्रवणं वयं कुर्मः। श्रीकृष्ण कथासङ्ग्रहः एवम् एकश्लोके कृतं वर्तते। आदौ देवकि देवि गर्भजननं गोपीगृहे वर्धनं मायापूतनिजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदन कौरवादिहननं कुन्तीसुताः पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम् इति। आदौ देवकि देवि गर्भजननम् इति वर्तते। इदानीं श्रीकृष्णः देवक्यां प्रादुर्बभूव। जननम् इत्युक्ते अस्मदादिवत् जन्म तस्य नास्ति, जन्म वा मरणं वा तस्य नास्ति। तथा च जननम् इत्यस्य अभिप्रायः कः इत्युक्ते केवलं प्रादुर्भावः, तदर्थमेव जनी प्रादुर्भावे इति धातुः। सः कृष्णः देवक्यां प्रादुर्बभूव। अस्माकं मनसि अपि श्रीकृष्णप्रादुर्भावः भवेत्। तत् कथं भवति इत्युक्ते, तस्य जनन नाम प्रादुर्भावः वर्तते खलु, तादृशक्रमं यदि ज्ञास्यामः तेन ज्ञायते। प्रथमतः षट् पुत्राः अभूवन्, तेषां मरणसञ्जातः, तदुत्तरं बलरामः प्रादुर्बभूव, तदुत्तरं श्रीकृष्णस्य अवतारसञ्जातः। एवमेव अस्मासु षण्णां नाशः भवेत्। ते के इत्युक्ते, कामक्रोधलोभमोहमदमात्सर्यादि नाशः यदा भवति तदानीं निर्मलता भवति, अस्माकं मनसः नैर्मल्यं सम्पद्यते। तदुत्तरं बलरामवत् अस्माभिः कर्तव्यम्। बलरामः शेषदेवस्य अवतारः। शेषः स्वसहस्रवदनेन भगवतः स्तोत्रं करोति। तद्वदेव अस्माभिः अपि भगवतः स्तोत्रं कार्यं, स्तवनं कर्तव्यं। तेन च सन्तुष्टः कृष्णः अस्माकं मनसि आगत्य स्थास्यति, रक्षणं करोति, मुक्तिं दास्यति च। तदुत्तरं गोपीगृहे वर्धनं। सः गोकुले तदनन्तरं गत्वा तेषां रक्षणम् इत्यादिकम् अकरोत्। तथा च तस्य वर्धनं कुत्र अभूत् इत्युक्ते, गोपीगृहे नाम गोकुले सञ्जातः। श्रीवादिराजचरणैः तत्र गोपिकायाः एवं श्रीकृष्णस्य च संवादः एवं रुक्मिणीशिवजयग्रन्थे न्यरूपी। तत्र एकदा श्रीकृष्णः नवनीतम् अपहरन् आसीत्। तदानीं गोपिकास्त्री आगत्य इमम् अगृह्णात्। तदुत्तरम् अप्राक्षीत्, ए कृष्ण, कुतः भवान् नवनीतम् अपहरसि? तथा कृष्णः अवदत्, वस्तुतः मार्दवं वस्तु ये कठोरहृदयवन्तः भवन्ति तेषु न भवेत्। नवनीतं तावत् बहु मार्दवोपेतं वस्तु। ईदृशवस्तु कठिनहृदयोपेत भवद्गृहे
न भवेदित्येतदर्थम् अहम् अपहरन्नस्मि इति अवादीत्। तदानीं गोपिकास्त्रियः स्त्रियाः बहु क्रोधः सञ्जातः। किं मां कठिनहृदयवन्तम् इति वदसि वा? भवान् कठिन हृदयोपेतः, कठिनशरीरोपेतः, यतोहि बाल्यावस्थायां केवल तव पादस्पर्शनेनैव शकटासुरः मरणं प्राप्तवान्, तथा च कः कठोर देहवान्? भवानेव इति सा कृष्णं प्रति अवादीत्। तदा बुद्धिमान् कृष्णः तां प्रति एवं प्रत्युत्तरं दत्तवान्, वस्तुतः मम पादः अपि बहु मृदु एव आसीत्, परन्तु यदा भवत्याः मां गृहीत्वा स्ववक्षस्थले मम पादस्पर्शं कृतवन्तः, तदानीं मम पादस्य काठिन्यं सञ्जातमस्ति। अन्यथा तु मम पादः बहु मार्दवोपेतः एव इति। ईदृशरीत्या कृष्णः अस्माकमपि वाक्चातुर्यं ददातु इति ते प्रार्थनां कुर्वन्ति। तदुत्तरं मायापूतनि जीवितापहरणं, पूतनीरूप राक्षस्याः जीवस्य अपहरणम् अनेन कृतमस्ति। अनेन अस्माभिः एवं चिन्तनं कर्तव्यं, श्रीकृष्णः पूतनीम् अहरत्, एवं तत्रत्य ऊर्वश्याः मुक्तिं प्रादात्। एवमेव अस्माभिः यदि दुष्टचिन्तनं क्रियते तदा तादृशदुष्टचिन्तनस्य नाशं कृत्वा ऊर्वशीरूपसाधुचिन्तनं श्रीकृष्णः प्रददातु इति प्रत्यहम् अस्माभिः तस्मिन् प्रार्थनां कुर्मः। तदुत्तरं गोवर्धनोद्धारणं, गोवर्धनस्य उद्धरणम् एषः अकरोत्। गोवर्धनस्य उद्धरणम् इत्युक्ते अस्माभिः अपि श्रीकृष्णचिन्तनं प्रतिदिनं कुर्मः, तर्हि अस्माकम् उद्धरणं नाम संसारसागरात् अस्मान् उद्धरति श्रीकृष्णः, अतः प्रत्यहं तस्य स्मरणं कुर्मः। तदुत्तरं कंसच्छेदनकौरवादिहननं कुन्तीसुतः पालनम् इति। कंस कौरवादि दुष्टान् संहृत्य तदुत्तरं ये पाण्डवाः सन्ति तेषां पालनं श्रीकृष्णः अकरोत्। अस्माकं मनसि अपि कौरवरूपदुष्टचिन्तनादिकं भवति, एवं पाण्डवरूपसाधुचिन्तनमपि भवति। यदि श्रीकृष्णं प्रतिदिनं स्मरामः तदा कौरवरूपदुष्टचिन्तनस्य संहारः भवति, तदानीं मनः श्रीकृष्णे एव भवति। तदुत्तरं पाण्डवरूपसाधुचिन्तनम् अस्मासु भवति, तेन च भगवद्ध्यानादिकं कर्तुं शक्नुमः, तेन च भगवदनुग्रहश्च भवति। अतः अस्माभिः प्रतिदिनं श्रीकृष्णस्मरणम् आवश्यकं। तद्भवेत् चेत् श्रीकृष्णेनैव तत्र अनुग्रहः कर्तव्यः भवति। एतत् सर्वमपि एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतं, भागवते श्रीकृष्णकथारूपेण कथितं वर्तते। ईदृशभागवतादि ग्रन्थान् पठित्वा श्रीकृष्ण अनुग्रहाय वयं सर्वेपि भाजः भवेम इत्युक्त्वा मम वाग्व्यापारात् विरमामि। श्रीकृष्णार्पणमस्तु।